पूजास्विष्ट नवाहुतयः बलिः पूर्णाहुति प्रणीता विमुख वास्तुमूर्ति निक्षेप आज्ञायाम् आकाशपदेवा जानुपरिमितखनित्वा मंजूषायां सप्तधान्यानि दद्योदनफलशैवालपुष्पाणि प्रक्षिप्य मूर्तिं निधाय प्रार्थयेत। पूजितोऽसि मया वास्तो होमाद्येरर्चनैः शुभे प्रसीद पाहि देवेश देहि मे गृहजं सुखं। सलिलसागरां पृथिवीं यथा वहसि मूर्धनि तथा मां वह कल्याणं सम्पत् सन्ततिभिः सह। नमस्ते वास्तुपुरुष भूशय्याभिरध प्रभो मद्गृहे धनधान्यादि समृद्धि कुरु सर्वदा। गर्ते पेटिकां संस्थाप्य मृदा जलेन पूरयेत। कांस्यपात्रे पञ्चगव्यं पञ्चपल्लवानि मङ्गलद्रव्याणि निक्षिप्य भीति प्रोक्षयेतः। पूर्वसन्धौ हस्तद्वयेन अभिमृशति श्रीर्यशश्च त्वां पूर्वसन्धौ रक्षेतां। दक्षिण यज्ञो दक्षिणाश्च त्वां दक्षिणसन्धौ रक्षेताम्। पश्चिमे अन्नब्रह्मणाश्च तां पश्चिमसन्धौ गोपायताम्। उत्तरे ऊर्जः सूनृते त्वां उत्तरसन्धौ गोपायताम्। गृहप्रदक्षिणां कुर्यात्। सूत्रवेष्टनं च पवमानं सूक्तपाठेन गृहस्य परितः दुग्धमिश्रितजलधारां कुर्यात्। ॐ पुनन्तु मा पितरः सौम्यासः पुनन्तु मा पितामहाः पुनन्तु प्रपितामहाः पवित्रेण शतायुखा पुनन्तु मा पितामहाः पुनन्तु प्रपितामहाः पवित्रेण शतायुखा विश्वमायुर्यश्रनवे। ॐ अग्न आयुगौखि पवस आ सुवोर्जमिख चनः आरे बाधस्व दुच्छुनाम। ॐ पुनन्तु मा देवजनाः पुनन्तु मनसा धियः पुनन्तु विश्वभूतानि जातवेदः पुनीहि माम्। ॐ पवित्रेण पुनीहि मा शुक्रेण देवदीद्यतत अग्ने कृत्वा क्रतुं रनु। ॐ यत्ते सवितः पवित्रेण शवेन च मां पुनीहि विश्वतः। वैश्वदेवी पुनतिं देव्या गाद्यस्यामिमां बहवयस्तन्वो वीतपृष्ठाः तया मदन्तः सदमादेखु वयगंस्याम पतयो रयीणाम्। श्रेयसम्पादनम् अभिषेकः विसर्जनः। ग्रह वास्तु में नैऋत्य में अन्य महाबलि का विधान। बलि देकर प्रार्थना करें। देव्यो देवा मुनीन्द्रा भुवनपतयो दानवः सर्वसिद्धाः यक्षा रक्षांसि नागा गरुडमुखखगा गुह्यका देवदेवाः। डाकिन्यो देववैश्यां हरिदधिपतयो मारुतो विघ्ननाथा प्रेताः भूताः पिशाचाः पितृमणनगराद्या दीपाः क्षेत्रपालाः। ते गृह्णन्तु बलिं सर्वे तृप्ता यान्तु बलिर्नमः। क्षमा प्रार्थना। भूतानि यानि वसन्ति तानि बलिं गृहीत्वा विधिवत् प्रयुक्तम् अन्यत्रयवासं परिकल्पय यान्तु क्षमन्तु तान्यत्र नमो अस्तु तेभ्यः।